नमो भगवते वासुदेवाय। राजोवाच बलेः पदत्रयं भूमेः कस्माद्धरिरयाचत। भूत्वेश्वरः कृपणवल्लब्धार्थोऽपि बबन्धतम्। एतद्वेदितुमिच्छामो महत्कौतूहलं हि नः। यज्ञेश्वरस्य पूर्णस्य बन्धनं चाप्यनागसः। श्रीशुक उवाच पराजितः श्रीरसुभिश्च हापितो हीन्द्रेण राजन् भृगुभिः सजीवितः। सर्वात्मना तानभजद्भृगून् बलिः शिष्यो महात्मार्थनिवेदनेन। तं ब्राह्मणा भृगवः प्रीयमाणा अयाजयन् विश्वजिता त्रिणाकम्। जिगीषमाणं विधिनाभिषिच्य महाभिषेकेण महानुभावाः। ततो रथः काञ्चनपट्टनद्धो हयाश्च हर्यश्वतुरङ्गवर्णाः। ध्वजश्च सिंहेन विराजमानो हुताशनादासहविर्भिरिष्टात्। धनुश्च दिव्यं पुरटोपनद्धन्तूडावरिक्तौ कवचं च दिव्यम्। पितामहस्तस्य ददौ च मालामम्लानपुष्पाञ्जलजं च शुक्रः। एवं स विप्रार्जितयोधनार्थस्तैः कल्पितः स्वस्त्ययनोऽथ विप्रान्। प्रदक्षिणीकृत्य कृतप्रणामः प्रह्लादमामन्त्य नमश्चकार। अधारुह्य रथं दिव्यं भृगुदत्तं महारथः। सुस्रग्धरोऽथ सन्नह्य धन्वी खड्गी धृतेषुधिः। हेमाङ्गदलसद्बाहुस्फुरन्मकरकुण्डलः। रराजरथमारूढोऽधिष्ण्यस्थ इव हव्यमाट्। तुल्यैश्वर्यबलश्रीभिः स्वयूथैर्दैत्ययूथपैः। पिबद्भिरिव खन्द्रिग्भिर्दहद्भिः परिधीनिव। वृतो विकर्षन्महतीमासुरीं ध्वजिनीं विभुः। ययाविन्द्रपुरीं स्मृद्धां कम्पयन्निव रोदसी। रम्यामुपवनोद्यानैः श्रीमद्भिर्नन्दनादिभिः। कूजद्विहङ्गमिथुनैर्गायन्मत्तमधुव्रतैः। प्रबालफलपुष्पोरुभारशाखामरद्रुमैः। हंससारसचक्राह्वकारण्डवकुलाकुलाः। नलिन्यो यत्र क्रीडन्ति प्रमदाः सुरसेविताः। आकाशगङ्गया देव्यावृतां परिखभूतया। प्राकारेणाग्निवर्णेन साट्टालेनोन्नतेन च। रुक्मपट्टकपाटैश्च द्वारैः स्फटिकगोपुरैः। जुष्टां विभक्तप्रपथां विश्वकर्मविनिर्मितां। सभाचत्वररथ्याढ्यां विमानैर्न्यर्बुदैर्युतां। शृङ्गाटकैर्मणिमयैर्वज्रविद्रुमवेदिभिः। यत्र नित्यवयोरूपा श्यामा विरजवाससः। भ्राजन्ते रूपवन्नार्यो ह्यर्चिर्भिरिव वह्नयः। सुरस्त्रीकेशबिभ्रष्टनवसौगन्धिकस्रजा। यत्रामोदमुपादाय मार्ग आवाति मारुतः। हेमजालाक्षनिर्गच्छद्धूमेनागुरुगन्धिना। पाण्डुरेण प्रतिच्छन्नमार्गे यान्ति सुरप्रियाः। मुक्तावितानैर्मणिहेमकेतुभिर्नानापताकावलभीभिरावृतां। शिखण्डिपारावतभृङ्गनादितां वैमानिकस्त्रीगलगीतमङ्गलाम्। मृदङ्गशङ्खानकदुन्दुभिस्वनैः सतालवीणामुरजर्ष्टिवेणुभिः। नृत्यैः सवाद्यैरुपदेवगीतकैर्मनोरमां स्वप्रभयाजितप्रभाम्। यान्न व्रजन्त्यधर्मिष्ठाः खलाभूतद्रुहशठाः। मानिनः कामिनो लुब्धा एभिर्हीना व्रजन्ति यत्। तान् देवधानीं सवरूथिनीपतिर्बहिः समन्ताद्रुरुधे पृतन्यय। आचार्यदत्तं जलजं महास्वनन्दध्मौ प्रयुञ्जन् भजमिन्द्रजोषितां।
मघवांस्तमभिप्रेत्य बलेः परममुद्यमं सर्वदेवगणोपेतो गुरुमेतदुवाचः भगवन्नुद्यमो भूयान् बलेर्नः पूर्ववैरिणः अविषह्यमिमं मन्ये केनासीत् तेजसोर्जितः नैनं कश्चित् कुतो वापि प्रतिव्योढुमधीश्वरः पिबन्निव मुखेनेदं लिखन्निव दिशो दश दहन्निव दिशो दृग्भिः संवर्ताग्निरिवोत्थितः ब्रूहि कारणमेतस्य दुर्धर्षत्वस्य मद्रिपोः ओजस्सहो बलं तेजो यत एतत्समुद्यमः गुरुरुवाच जानामि मघवञ्छत्रोरुन्नतेरस्य कारणं शिष्यायोपभृतं तेजो भृगुभिर्ब्रह्मवादिभिः भवद्विधो भवान् वापि वर्जयित्वेश्वरं हरिं नास्य शक्तः पुरस्थातुं कृतान्तस्य यथा जनाः तस्मान्निलयमुत्सृज्य यूयं सर्वे त्रिविष्टपम् यातकालं प्रतीक्षन्तो यतः शत्रोर्विपर्ययः एष विप्रबलोदर्कः सम्प्रत्योर्जितविक्रमः तेषामेवापमानेन सानुबन्धो विनङ्क्ष्यति एवं सुमन्त्रितार्थास्ते गुरुणार्थानुदर्शिना हित्वा त्रिविष्टपञ्जग्मुर्गीर्वाणाः कामरूपिणः देवेष्वथ निलीनेषु बलिर्वैरोचनः पुरीं देवधानीमधिष्ठाय वशन्निन्ये जगत्त्रयम् तं विश्वजयिनं शिष्यं भृगवः शिष्यवत्सलाः शतेन हयमेधानामनुव्रतमयाजयन् ततस्तदनुभावेन भुवनत्रयविश्रुतां कीर्तिं दिक्षु वितन्वानः सरेज उडुराडिव बुभुजे च श्रियं स्पृद्धान् द्विजदेवोपलम्भितां कृतकृत्यमिवात्मानं मन्यमानो महामनाः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे पञ्चदशोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।